विश्वानि देव सवित दुरितानि पराशुभ यद्भद्रं तन्न आशुभ ॐ हिरण्यगर्भ समवर्तताग्रे भूतस्य जाता पतिरेकासि सदाधार पृथिवी जामुते मां कस्मै देवाय हविषा विधेम ॐ यात्मदा बलदायस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायावृतं यस्य मृत्यो कस्मै देवाय हविषा विधेम ॐ या प्राणतो निमिषतो महित्वैकैद्राजा जगतो बभूव यैषे अस्य द्विपदश्चतुष्पद कस्मै देवाय हविषा विधेम ॐ येन द्यौरुग्रावृथिवी च दृढा येन स्वास्थभितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम ॐ प्रजापतेन त्वदेतान्यन्यो विश्वायातानि परितापभूव यत्कामास्ते दुहुमस्तन्नोऽस्तु वयं स्याम पतयो रयीणाम् ॐ स नो बन्धुर्जनिता सविधाता धामानि वेदभुवनानि यत्र देवामृतमानशानाश्रिते धामन्नध्यैरयन्त ॐ अग्नेरय सुपधाराये अस्मान् विश्वानि देववयुनानि विद्वा युयोध्यस्मद्युराणमेनो भूयिष्ठान्तेन मौक्तिं विधेम इति ईश्वर स्तुति प्रार्थना उपासना मन्त्रः।